धनेन न रमामहे खलजनान्न सेवामहे न चापलमयामहे भवभयान्न दूयामहे स्थिरान्तनुमहेतरां मनसि किंच काञ्चीरतस्मरान्तककुटुम्बिनी चरणपल्लवोपासनाम्। धनेन धमः प्रणः न रमामहे खलजनान् is a compound word khamah pranah न सेवामहे न चापलम अयामहे चापलमयामहे bhavabhayat is a compound word both bha samah pranah. The th in the end changes to n because of sandhi na bhavabhayan because of sandhi duyamahe dhanena na ramamahe khalajananna sevamahe न चापलमयामहे भवभयान्न दूयामहे स्थिरां थीस् महाप्रणः तनुमहेतरां स्थिरान्तनुमहेतरां because of sandhi anuswara changes to nu there. मनसि किं च becomes kincha because of sandhi. काञ्चीरतस्मरान्तक कुटुम्बिनी चरण पल्लवोपासनाम् all together. काञ्चीरतस्मरान्तक कुटुम्बिनी चरणपल्लवोपासनाम् is a compound word. स्थिरान्तनुमहेतरां मनसि किंच काञ्चीरतस्मरान्तक कुटुम्बिनी चरणपल्लवोपासनाम्। धनेन न रमामहे खलजनान्न सेवामहे न चापलमयामहे भवभयान्न दूयामहे स्थिरान्तनुमहेतरां मनसि किंच काञ्चीरतस्मरान्तककुटुम्बिनी चरणपल्लवोपासनाम्। सुराः परिजना वपुर्मनसि जाय वैरायते त्रिविष्टपनितम्बिनी कुचतटी च केलीगिरिः गिरः सुरभयो वयस्तरुणिमा दरिद्रस्य वा कटाक्षसरणौ क्षणन्निपतितस्य कामाक्षिते। सुराः विसर्ग changes to उपध्मानीय परिजनाः सुराः परिजनाः because of sandhi परिजनाः विसर्ग is dropped because of sandhi वपुः विसर्ग changes to रेफा मनसि जाय is a compound word vapur manasi jaya because of sandhi vairayate trivishtapa nitambini kuchatati all together trivishtapa nitambini kuchatati is a compound word cha keligirihi is a compound word suraf parijana vapur manasi jaya vairayate त्रिविष्टपनितम्बिनी कुचतटी च केलीगिरिः गिरः विसर्ग changes to sudar surabhayah bhamah pranah गिरः surabhayah because of sandhi surabhayah becomes surabhayo vayah visarga changes to sudar tarunima vayas tarunima because of sandhi daridrasya va katakshasaranau is a compound word kshanam निपतितस्य क्षणन्निपतितस्य because of sandhi anuswara changes to nu there कामाक्षि ते गिरः सुरभयो वयस्तरुणिमा दरिद्रस्य वा कटाक्षसरणौ क्षणन्निपतितस्य कामाक्षि ते सुराः परिजना वपुर्मनसि जाय वैरायते त्रिविष्टपनितम्बिनी कुचतटी च केलीगिरिः गिरः सुरभयो वयस्तरुणिमा दरिद्रस्य वा कटाक्षसरणौ क्षणन्निपतितस्य कामाक्षि ते।